योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः फाल्गुनमासे शुक्लपक्षे अष्टम्यां भृगुवासरे एतदनुसारं मार्च मासस्य सप्तमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकं विवेकचूडामणेः यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः कथयन्ति यत् विवेकचूडामणिः इति यः एकः दार्शनिकग्रन्थः अस्ति। एतस्य ग्रन्थस्य निरूपणं भगवत्पादैः सर्वेपि मानवाः दार्शनिकं तत्त्वं विद्युः जानीयुः। तस्मिन् सन्दर्भे तेषां शिष्याणां जिज्ञासानुगुणम् एतस्य प्रणयनं कुर्वन्ति। अत्र अग्रिमः श्लोकः यः अस्ति तत् तात्पर्यपूर्वकं वयं ज्ञातुम् अत्र नम्रप्रयासं कुर्मः। सदेव दत्तोऽयमिति चैकता
विरुद्धधर्मांशमपास्य कथ्यते यथा तथा तत्त्वमसीति वाक्ये विरुद्धधर्मानुभयत्र हित्वा संलक्ष्य चिन्मात्रतया सदात्मनोरखण्डभावः परिचीयते बुधैः एवं महावाक्यशतेन कथ्यते ब्रह्मात्मनौरेक्यमखण्डभावः। द्वयोः श्लोकयोः पदच्छेदं कृत्वा किं तात्पर्यं तद् ज्ञास्यामः। सः देवदत्तः अयम् इति इह च एकता विरुद्ध धर्मांशम् अपास्य कथ्यते यथा तथा तत् त्वम् असि इति वाक्ये विरुद्ध धर्मान् उभयत्र हित्वा संलक्ष्य चिन्मात्रतया सदात्मनोः अखण्डभावः परिचीयते बुधैः एवं महावाक्यशतेन कथ्यते ब्रह्मात्मनोः ऐक्यम् अखण्डभावः इति पदच्छेदः। सः अयं देवदत्तः, सः अयं देवदत्तः। अनेन एतस्य प्रसंगस्य एतस्य श्लोकस्य प्रारम्भः भवति। सः अयं देवदत्तः। तर्हि अत्रापि सः इति पुल्लिङ्गाय प्रयोगः तदा भवति यदा कश्चित् जनः दूरे भवति। अयम् इति शब्दप्रयोगः तदा भवति यदा कश्चित् निकटे भवति। समीपे भवति चेत् अयं, दूरे भवति चेत् सः। सः अयं देवदत्तः इति वाक्यप्रयोगः कृतः। चर्चा चलति तत्त्वमसि इति महावाक्यं लक्षणया अस्माभिः ज्ञेयमस्ति इति। तर्हि अत्रापि सः अयं देवदत्तः संस्कृतभाषायां नाटकेषु प्रायः एतादृशाः वाक्यप्रयोगाः भवन्ति। एषः अयमागतः, तर्हि तत्रापि लक्षणायाः प्रयोगः कर्तव्यः भवति। अयं स एव देवदत्तः अस्ति यस्य देवदत्तस्य अस्माभिः चर्चा क्रियते वा प्रतीक्षा क्रियते। सः अयं देवदत्तः वा अयं सः देवदत्तः। एतस्मिन् वाक्ये विरुद्धधर्मस्य द्वौ शब्दौ स्तः, सः अयम्। तद्वत् तत्त्वमसि तत्रापि तत् एवं त्वम् इत्यनयोः या चर्चा वर्तते सा एव चर्चा अत्रापि एतस्मिन् श्लोके अपि उदाहरणरूपेण प्रोक्ता अस्ति। तर्हि यः विद्वान् भवति सः तु सहजतया जानाति यदत्र एवं प्रकारेण वर्तते। वस्तुतः सामान्यजनः अपि जानाति, किन्तु एतादृशेषु वाक्येषु लक्षणा भवति इति सर्वे न जानन्ति। अतः लक्षणायाः स्वरूपं प्रतिपादयितुं वा एवं प्रकारेण एतादृशेषु वाक्येषु लक्षणायाः आवश्यकता भविष्यति तद् ज्ञातुं पुनः अत्र भगवत्पादाः अनेन माध्यमेन कथयन्ति। अतः सावधानपूर्वकं सावधानतया
यदि वयं शृण्मः ज्ञास्यामः चेत् विशुद्धज्ञानं भविष्यति। कारणं वेदेषु श्रुतिषु सहस्राधिकवाक्यानि सन्ति। एवं च वेदवचनानि सामान्यानि न भवन्ति, महत्वपूर्णानि भवन्ति, तात्पर्यपूर्णानि भवन्ति, गूढरहस्यप्रतिपादकानि भवन्ति। तर्हि तेषां वाक्यानां सर्वादौ अनुसन्धानं कर्तव्यं भवति। अत्र किं कथनस्य तात्पर्यं वर्तते? कारणं वेदवचनमस्ति, वेदसंहिता अस्ति। संहिता शब्दस्य स एव अर्थः भवति यस्य ग्रन्थस्य यस्मिन् ग्रन्थे प्रयुक्तानाम् अक्षराणाम् अपि बाहुल्यं भवति, महत्वं भवति। एकैकम् अक्षरं पुंसां महापातकनाशनं यथा उक्तमस्ति तद्वत् वेदसंहिता इति शब्दप्रयोगे संहिता शब्दस्य अर्थः भवति यस्य एकः अपि वर्णः, एकमपि अक्षरं निरर्थकं नास्ति। वर्णः निरर्थकः नास्ति, अक्षरं निरर्थकं नास्ति, महत्वपूर्णः वर्णः अस्ति, अर्थगाम्भीर्यम् अक्षरेपि भवति, तदा संहिता इति शब्दस्य प्रयोगः भवति। तर्हि अत्र सावधानपूर्वकं यदि अस्माभिः श्रूयते चेत् ज्ञातुं शक्यते यत् अत्र जीवब्रह्मणोः ऐक्यं प्रतिपादितं वर्तते। वेदसंहितासु चतुर्षु वेदेषु बहूनि महावाक्यानि सन्ति, येषु महावाक्येषु जीवब्रह्मणोः ऐक्यं प्रतिपादितं स्यात्। अत्र तत्त्वमसि इति महावाक्येन अस्माभिः किं ज्ञेयमस्ति? भवतु तत् इति सर्वनामसंज्ञकशब्दः, तत् शब्दः अस्ति नपुंसकलिङ्गे प्रथमा एकवचनं द्वितीया एकवचनं च भवति। एवं च त्वम् इति युष्मद् शब्दस्य प्रथमा एकवचनं भवति। भिन्नः शब्दः अस्ति तत्, तद्वत् भिन्नः शब्दः अस्ति युष्मत्। तथापि द्वयोः ऐक्यं, द्वयोः साहचर्यं, द्वयोः संगतिः कया रीत्या भवति तदत्र भगवत्पादाः कथयन्ति। कारणम् अस्माकं शास्त्रेषु, उपनिषत्सु, वेदेषु तत्त्वमसि इति महावाक्यस्य बहुविस्तृता चर्चा वर्तते, बहुविस्तृता चर्चा अस्ति। किन्तु महानुभावैः चर्चा कृता अस्ति इति कृत्वा एवमेव चर्चा नास्ति। किन्तु यदि सामान्यतया अवगम्यते अत्र द्वयोः मध्ये कः भेदः चेत् विस्तृतचर्चायाः आवश्यकता नास्ति। तथापि अनेन व्याजेन जहल्लक्षणा अजहल्लक्षणा इत्यस्यापि ज्ञानं भवति। किन्तु श्रुतिवचनमस्ति। किं वचनमस्ति? तत्त्वमसि इति श्रुतिवचनमस्ति। अतः वेदे लघुवाक्यमपि भवति चेत् तस्य विस्तृतः अर्थः भवति। अस्माभिः विचार्यते बहु सामान्य अर्थः अस्ति। यथा मातृदेवो भव इति एकं वेदवचनमस्ति। तर्हि मातृदेवो भव इत्यस्य वेदवचनस्य कः अर्थः? पितृदेवो भव इत्यस्य वेदवचनस्य कः अर्थः? तद्वत् आचार्यदेवो भव इत्यस्य वेदवचनस्य कः अर्थः? किं तात्पर्यं? तर्हि गुर्जरभाषायां यथा एतेषां वाक्यानां अर्थः क्रियते तादृशः न भवति। मातरं देवं मन्यमानो भव, पितरं देवं मन्यमानो भव, आचार्यं देवं मन्यमानो भव। अस्माभिः गुर्जरभाषायाम् उच्यते माता देवसमाना अस्ति, पिता देवसमानः अस्ति, आचार्यः देवरूपः अस्ति इति अस्माभिः अर्थः क्रियते। किन्तु तथा नास्ति।
माता देवः अस्ति इति विचारयुक्तः त्वं भव। पिता एव देवः अस्ति इति विचिन्त्य त्वं तादृशो भव। तर्हि मातृदेवो भव पितृदेवो भव इत्यत्र भव क्रियापदमस्ति। तर्हि भव इति क्रियापदस्य कर्तृपदं भवति त्वं। त्वं मातृदेवो भव, त्वं पितृदेवो भव, त्वं आचार्यदेवो भव, त्वं अतिथिदेवो भव। महत्वपूर्णानि वाक्यानि सन्ति। सामान्यतया इदानीं वर्तमानसन्दर्भे एतस्य विपरीततया केचन जनाः अर्थं कुर्वन्ति, किन्तु शब्दानाम् अध्ययनेन, विलोकनेन, चिन्तनेन, पूर्वापरसन्दर्भेण एतस्य मूलं तात्पर्यं किम् इत्यस्मिन् सन्दर्भे यदि अर्थः क्रियते चेत् ज्ञातुं शक्यते। तर्हि अत्रापि उक्तमस्ति यत् श्रुतिवचनमस्ति, किन्तु श्रुतिवचनेषु चत्वारः वेदाः सन्ति, बहूनि तत्र वाक्यानि सन्ति, किन्तु प्राचुर्यतया यदि वेदवचनेषु प्राचुर्यतया यदि किमपि अवलोक्यते चेत् जीवब्रह्मणोः ऐक्यम् इत्यस्मिन् सन्दर्भे एव अधिकानि वचनानि सन्ति। जीवब्रह्मणोः ऐक्यम्। अन्ततो गत्वा भगवद्गीतायां यथा भगवान् कथयति ममैवांशो जीवलोके जीवभूतः सनातनः। तर्हि वेदवचनस्यैव विस्तारः। कारणं भगवान् वदति चेत् वेदवचनमेव भवति। अतः गीतायामपि भगवता उक्तं वर्तते। भगवता यानि वचनानि उक्तानि सन्ति तानि सर्वाण्यपि वचनानि वेदतुल्यानि सन्ति। वेदतुल्यानि सन्ति इति न, वेदवचनानि एव सन्ति। ममैवांशो जीवलोके, स्वयं भगवान् कथयति ये केचन जीवाः सन्ति 84 लक्षपरिमिताः याः योनयः सन्ति तासु सर्वासु योनिषु यः जीवः अस्ति स मम एव अंशः अस्ति। तेषां सर्वेषामपि जीवानाम् अहम् अंशी अस्मि इति भगवान् कथयति। भगवान् अंशी अस्ति, अन्ये सर्वेपि जीवाः अंशभूताः सन्ति, अंशाः सन्ति। तर्हि श्रुतिवचनं, यस्य श्रुतिवचनस्य प्रतिपाद्यविषयः कः वर्तते? श्रुतयः किं वदन्ति? श्रुतयः तर्हि जीवब्रह्मणोः ऐक्यविषये एव श्रुतयः वदन्ति। यदा अस्माभिः उच्यते यत् ईश्वरः अनन्तः अस्ति, ईश्वरः नित्यः अस्ति, सः सर्वव्यापी अस्ति, सः परमानन्दस्वरूपः अस्ति, सः परिपूर्णः अस्ति। सर्वाण्यपि विशेषणानि ईश्वराय एव सन्ति। कारणम् ईश्वरः अनन्तः अस्ति। ईश्वरः अनादि अस्ति। एकः शब्दः अस्ति अनादि, द्वितीयः शब्दः अस्ति अनन्तः। यस्य आदिभागः नास्ति सः अनादि, यस्य अन्तः नास्ति सः अनन्तः। तर्हि अनादि इति शब्देनैव अनन्तशब्दस्य पुनः अर्थबोधः भवितुम् अर्हति, किन्तु तथापि अस्माभिः वक्तव्यं भवति यत् अयम् अनादि अस्ति, अयम् अनन्तः अस्ति। अनादि इति उच्यते चेत् अजन्मा अस्ति इति उच्यते चेत् अमृत्यु अस्ति एतदपि वक्तुं शक्यते। यस्य जन्म नास्ति तस्य मृत्युः अपि नास्ति, किन्तु तथापि अस्माभिः द्वयोः सङ्गतिस्तु योजनीया भवति। अतः अत्र एतानि सर्वाण्यपि विशेषणानि प्रयुक्तानि सन्ति। ईश्वरः अनन्तः, ईश्वरः नित्यः, सः सर्वव्यापी। सर्वव्यापी अर्थात् सर्वेषु जीवेषु, सर्वेषु पदार्थेषु, सर्वेषु वस्तुषु यस्य व्याप्तिः अस्ति, यस्य संगतिः अस्ति, यस्य उपस्थितिः अस्ति, यस्य सत्ता अस्ति, तादृशः अस्ति इति कृत्वा सर्वव्यापी। सर्वेषामपि ईश्वरः नित्यः अस्ति। नित्यः अस्ति अर्थात् त्रिकालेषु यस्य उपस्थितिः भवति। भूतकाले अपि आसीत्, वर्तमाने अस्ति, भविष्ये भविष्यति। नित्यः अस्ति। अस्माकं स्थितिः नित्या नास्ति। यः वयम् आस्म, अद्य वयं स्मः,
किन्तु श्वः वयं भविष्यामः वा न भविष्यामः इति न जानीमः। किन्तु ईश्वरः इत्थं वक्तुं शक्नोति, अहं सत्युगे आसम्, अहं त्रेतायुगे आसम्, अहं द्वापरयुगे आसम्, अहं कलियुगे अस्मि, पुनः यदा सत्युगम् आगमिष्यति चेदहं तदानीमपि भविष्यामि, भविष्यामि एव इति सः वक्तुं शक्नोति। इति कृत्वा सः नित्यः, सर्वगतः, स्थाणुः, अचलः, अयं सनातनः। भगवद्गीतायां भगवतः यानि विशेषणानि प्रदत्तानि सन्ति तत्रापि अत्रापि उक्तं सः परिपूर्णः अस्ति। ईश्वरस्य यानि विशेषणानि सन्ति बहु महत्त्वपूर्णानि विशेषणानि सन्ति, सः परिपूर्णः अस्ति, आप्तकामः अस्ति। तर्हि अत्र पुनः उक्तं परमानन्दस्वरूपः, यस्य आनन्दः अखण्डितः अस्ति इति कृत्वा अस्माभिः उच्यते अखण्डानन्दः। अस्माकम् आनन्दः अपि आनन्दः अस्ति, किन्तु खण्डानन्दः, खण्डे खण्डे विभक्तः अस्ति। कदाचित् आनन्दावस्थायां भवामः, कदाचित् न भवामः, किन्तु ईश्वरः अखण्डानन्दः। रामः अयोध्यायां भवति चेदपि आनन्दः, अरण्ये भवति चेदपि आनन्दः, पुनः किष्किन्धायां सुग्रीवेण सह मैत्रीं करोति चेदपि आनन्दः, समुद्रः मार्गं ददाति न ददाति चेदपि आनन्दः, लङ्कां प्रविशति आनन्दः, रावणः मारितः चेदपि आनन्दः। अर्थात् सर्वासु अवस्थासु तेन आनन्दानुभूतिः क्रियते। तद्वत् भगवान् श्रीकृष्णः मथुरायाम् अवतरति, कारागृहे अवतरति, तथापि आनन्दः। जन्माद्यस्य यतः, जन्म धृत्वा साक्षात् मथुरातः गोकुलं प्रति गच्छति चेदपि आनन्दः। गोकुले पुनः मातरं विना पितरं विना तत्रैव तिष्ठति, आनन्दावस्थायां तिष्ठति। पुनः यदा गोकुलं त्यक्त्वा आगच्छति चेत् आनन्दः, द्वारिकायां तिष्ठति चेत् आनन्दः। सुवर्णस्य द्वारिकायां भवति चेदपि आनन्दः, गोकुले भवति यत्र सुवर्णं न अवलोक्यते न कल्प्यते तथापि तत्र आनन्दः। इति कृत्वा तस्य नाम अस्ति अखण्डानन्दः, परिपूर्णानन्दः, परमानन्दः। कारणं तस्य आनन्दः पूर्णः अस्ति, अस्माकम् आनन्दः अपूर्णः अस्ति। अयमेव भेदः। किन्तु मनुष्यः परिच्छिन्न दुःखी अपूर्णः, खण्डे खण्डे विभक्तः अस्ति। मनुष्यस्य स्वभावः कीदृशः भवति? प्रातःकाले सः सत्त्वगुणे भवति, मध्याह्ने रजोगुणे भवति, रात्रौ पुनः तमोगुणे भवति। ईश्वरस्तु गुणातीतः अस्ति इति कृत्वा गुणैः सह तस्य सम्पर्कः नास्ति, सम्बन्धः नास्ति। तर्हि एतद्वचनं यदि सम्यक् प्रकारेण यदि अवगन्तव्यमस्ति चेत् इदमेव ज्ञेयं वर्तते। भवतु अयं जीवः परमात्मनः एव अंशः अस्ति, किन्तु तथापि द्वयोर्मध्ये कश्चित् भेदः अस्ति। सः भेदः केन ज्ञातुं शक्यते? शब्दब्रह्मणा ज्ञातुं शक्यते। अस्माकं पार्श्वे शास्त्राणि सन्ति, वेदाः सन्ति, पुराणानि सन्ति इति कृत्वा वयं ज्ञातुं प्रभवामः। एतादृशं दार्शनिकं चिन्तनं कदाचित् अन्येषु धर्मेषु अन्येषां धर्मग्रन्थानाम् उपासनया ज्ञातुं न शक्यते। तादृशं दार्शनिकं चिन्तनम् अत्र अस्माकं सर्वेषु शास्त्रेषु निरूपितं वर्तते। कारणम् ईश्वरः चैतन्यरूपः अस्ति, ईश्वरः चैतन्यभूतः अस्ति। अतः अत्र एतस्य चैतन्यतत्त्वस्य यदि अर्थः प्राप्तव्यः अस्ति चेत् ज्ञातुं शक्यते। अयम् ईश्वरः कीदृशः? चैतन्यस्वरूपः। चैतन्यरूपस्य ईश्वरस्य अत्र बोधः भवति। शास्त्राणि किं कुर्वन्ति? ईश्वरस्य स्वरूपं प्रतिपादयन्ति, ईश्वरस्य स्वरूपं प्रतिपादयन्ति। ईश्वरः कीदृशः तदपि वर्णितमस्ति। यथा श्रीमद्भागवत महापुराणे प्रथमस्कन्धे 9मे अध्याये भीष्मः यदा भगवतः स्तुतिं चकार
भीष्मः भगवन्तं स्तौति तस्मिन् समये भगवत् स्वरूपं तेन निरूपितं यद् मया कुरुक्षेत्रे युद्धावसरे एवं प्रकारेण भवतां तच्चैतन्य स्वरूपं विलोकितं वर्तते। त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं। तर्हि एवं प्रकारेण भगवत् स्वरूपं तत्र प्रतिपादितं वर्तते। अतः एतत् तथ्यं ज्ञातुम् एतत् सत्यं ज्ञातुम् अस्माभिः शास्त्राणि सेवितव्यानि भवन्ति। शास्त्राणां श्रवणं, शास्त्राणां पठनं, शास्त्राणां चिन्तनं किमर्थं? कारणं तत्र सनातनसिद्धान्ताः निरूपिताः सन्ति, अतः तेषाम् उपासना अस्ति। जडं जगत् कीदृशम् एवं च चैतन्यस्वरूपं कीदृशम् इत्यनयोः संपूर्णतया सम्यक् भेदः प्रतिपादितः वर्तते। अस्माभिः सह किम् आगमिष्यति, किं किं च अत्र संस्थाप्य अस्माभिः गन्तव्यमस्ति, सर्वं तत्र निरूपितमस्ति। अतः शास्त्राणि कथयन्ति अस्माभिः सह यद् आगमिष्यति तस्य उपार्जनं कर्तव्यं, यद् न आगमिष्यति तत्तु अत्रैव त्यक्त्वा गन्तव्यमस्ति। धनानि भूमौ पशवश्च गोष्ठे भार्या गृहद्वारि जना श्मशाने देहश्चितायां परलोकमार्गे कर्मानुगो गच्छति जीव एकः। एकः जीवः गच्छति, तेन जीवेन सह अन्यत् किमपि न गच्छति। कुत्र एतत् सर्वं निरूपितम्? अन्येषु धर्मग्रन्थेषु एतादृशाः सिद्धान्ताः, एतादृशं दार्शनिकं चिन्तनम् अस्ति इति अहं न जाने। कारणं सर्वेषामपि धर्माणां ये धर्मग्रन्थाः सन्ति ते अस्माभिः न अधीताः, किन्तु भारतीयदार्शनिकसिद्धान्तान् निरूपयन्ति शास्त्राणि स्पष्टतया एतत् स्पष्टं कुर्वन्ति तानि शास्त्राणि। अयं देवदत्तः, सः अयं देवदत्तः इत्यत्र विरुद्धधर्मी द्वौ शब्दौ तादृशौ स्तः ययोर्मध्ये विरोधः अस्ति। सः अयम्, एतयोः सङ्गमः न भवति, किन्तु लक्षणया सङ्गमः भवति। नान्यथा सः दूरे अस्ति, एषः निकटे अस्ति। देवदत्तः कुत्र अस्ति? सः देवदत्तः वा एषः देवदत्तः, एवं प्रकारेण वक्तुं शक्यते। सोऽयं देवदत्तः एवं प्रकारेण उच्यते चेत् कथं ज्ञातुं शक्यते? यस्य देवदत्तस्य अस्माभिः चर्चा कृता स एव अयं देवदत्तः इति अत्र कथनस्य तात्पर्यम्। एवं प्रकारेण यदि वक्तव्यमस्ति चेत् वक्तुं प्रभवामः। तर्हि अत्र अयं देवदत्तः सोऽयं देवदत्तः इत्यत्र दूरे अस्ति सः देवदत्तः वा निकटे अस्ति इति देवदत्तः? अयं सः एव देवदत्तः अस्ति, सः अयमेव देवदत्तः अस्ति। एवं प्रकारेण अस्माभिः अवगन्तव्यं भवति। केन प्रकारेण नाम गुर्जरभाषायामपि एतादृशस्य वाक्यस्य प्रयोगस्तु अस्माभिः क्रियते एव, किन्तु संस्कृते उदाहरणमपि तथैव दत्तं वर्तते। देवदत्तस्य उदाहरणम् आगच्छति विशेषतया सोऽयं देवदत्तः। तद्वत् पीनो देवदत्तः दिवा न भुङ्क्ते एतादृशमपि एकं वाक्यमस्ति। तत्रापि देवदत्तशब्दः प्रयुक्तः अस्ति। पीनो देवदत्तः दिवा न भुङ्क्ते। पीनः नाम बहु स्थूलः देवदत्तः दिवा अर्थात दिवसे न भुङ्क्ते अर्थात न खादति। तर्हि अनेन रात्रिभोजनं व्यज्यते इति तत्र पुनः लिखितमस्ति। स्थूलः अस्ति देवदत्तः, किन्तु दिवसे भोजनं न करोति। तर्हि भोजनं न करोति, दिवसे भोजनं न करोति चेदित्यस्य तात्पर्यं किं? तर्हि सः रात्रौ भोजनं करोति। देवदत्तस्य एकः एव पुत्रः, स एव ज्येष्ठः, स एव कनिष्ठः। एतादृशमपि एकम् उदाहरणम् अस्ति। एकः देवदत्तः अस्ति, देवदत्तस्य एकः एव पुत्रः, स एव ज्येष्ठः, स एव कनिष्ठः। देवदत्तः इति एकः पिता अस्ति, तस्य एकः पुत्रः अस्ति, सः तत्र स्थितः अस्ति। कश्चित् आगच्छति, पृच्छति कोऽयम्? अयं मम ज्येष्ठपुत्रः।
सः विचारयति अयं ज्येष्ठपुत्रः अर्थात् कश्चित् कनिष्ठपुत्रः अस्ति, किन्तु यदि अपरः द्वितीयः जनः आगच्छति, सः पृच्छति कोऽयं, तर्हि सः वदति अयं मम कनिष्ठपुत्रः। तर्हि सः विचारयति कनिष्ठपुत्रः अयमस्ति इत्यस्य अर्थः भवति ज्येष्ठपुत्रः कश्चिदस्ति। किन्तु अत्र उदाहरणे किम् उक्तं, वाक्यं किम् अस्ति, देवदत्तस्य एकः एव पुत्रः, स एव ज्येष्ठः, स एव कनिष्ठः। एकः एव पुत्रः अस्ति, ज्येष्ठपुत्रः एतदपि वक्तुं शक्यते, कनिष्ठपुत्रः एतदपि वक्तुं शक्यते। कथनस्य तात्पर्यम् एतादृशेषु उदाहरणेषु प्रायः देवदत्तः शब्दः प्रयुक्तः वर्तते। देवेन दत्तः, देवदत्तः। यत्किमपि दत्तमस्ति परमात्मना प्रदत्तमस्ति, यत्किमपि प्रदत्तमस्ति विभुना प्रदत्तमस्ति, यत्किमपि प्रदत्तमस्ति देवेन दत्तमस्ति इति कृत्वा देवदत्त एतादृशस्य शब्दस्य प्रयोगः क्रियते, येन शाब्दबोधेनापि मम पार्श्वे यत्किमपि अस्ति तद् भगवत्कृपाप्रसादेन अस्ति एतादृशः भावः भवेत् इति कृत्वा उदाहरणेषु अपि देवदत्तशब्दस्य प्रयोगः क्रियते। विचारयन्तु कीदृशी अस्माकं परम्परा अस्ति। भवतु उदाहरणं देयमस्ति, उदाहरणाय एकस्य नाम्नः प्रयोगः कर्तव्यः अस्ति, तथापि तद् नाम कीदृशं वर्तते, देवदत्तः। देवदत्तः इत्यस्य द्वौ अर्थौ भवतः। देवदत्तः नाम देवेन दत्तः देवदत्तः एतादृशः। अयं दत्तदेवः। दत्तदेव नाम भगवतः 24 अवताराः सन्ति, तत्र एकः अवतारः अस्ति दत्तात्रेयः। मया अहं दत्तः इति देवदत्तः। तर्हि अत्रापि सः अयं देवदत्तः, अयं सः देवदत्तः, एवं प्रकारेणापि वाक्यान्तरेण वक्तुं शक्यते। तर्हि देशकालानुसारं वाक्यं तु उच्यते, किन्तु कीदृशः देशः अस्ति, कीदृशः कालः अस्ति, तेनाधारेण तस्य वाक्यस्य अर्थः भवति। तेनाधारेण तस्य वाक्यस्य अर्थः भवति। तर्हि एकं वाक्यमस्ति, गतोस्तमर्कः, एतादृशं वाक्यमस्ति। गतोस्तमर्कः इत्यस्य वाक्यस्य अर्थः भवति सूर्यः अस्ताचलं गतः। एतादृशमेव वाक्यम् उच्चारितं केनचित् एकेन जनेन। किमुक्तं, गतोस्तमर्कः, इदानीं सूर्यः अस्तं गतः। तर्हि एतस्य वाक्यस्य कियन्तः अर्थाः भवन्ति, तर्हि यः विप्रः भवति, ब्राह्मणः भवति, सः ब्राह्मणः विप्रः द्विजः यदि इदं वाक्यं शृणोति यत् सूर्यः अस्ताचलं गतः इत्यस्य अर्थः भवति मया सायंकालिना संध्या कर्तव्या अस्ति इति समयः आगतः इति कथयति। काचित् नारी भवति एवं च इदं वाक्यं शृणोति यत् गतोस्तम अर्कः अर्थात् सायंकालः जातः, अर्थात् मया पुनः रात्रिभोजनं निर्मातुं पाकशालां गन्तव्यमस्ति। गतोस्तमर्कः इति कश्चित् एकः कृषकः शृणोति, कृषिकार्यं करोति, स्वक्षेत्रे अस्ति, एवं च सूर्य अस्ताचलं गतः इति वाक्यं श्रुतं चेत् सः किम् अवगच्छति, इदानीं सायंकालः जातः, मया पुनः स्वगृहं गन्तव्यमस्ति। गतोस्तमर्कः एकमेव वाक्यमस्ति, किन्तु विविधेषु स्थानेषु विविधेषु जनेषु तस्य भिन्नः भिन्नः अर्थः तैः स्वीक्रियते। संस्कृतस्य इदं वैशिष्ट्यं वर्तते। उदाहरणानि उत्तमानि प्रदत्तानि सन्ति इति कृत्वा अत्र पुनः उक्तं वर्तते यत्किमपि वाक्यम् उच्यते। अद्य व्याख्यानस्य उपसंहारः एकेन विशिष्टेन वाक्येन क्रियते। विशिष्टेन वाक्येन नाम एकं तात्पर्यं प्रतिपाद्यते। किं तात्पर्यं, यः कोऽपि जनः यत्किमपि वाक्यं वदति तस्य वाक्यस्य देशानुसन्धाने कालानुसन्धाने अर्थं अवगन्तव्यं भवति, तस्य अर्थः अवगन्तव्यः भवति। सर्वेषामपि वाक्यानां समानाः एव अर्थाः भवन्ति इति न। कस्मिन् देशे वाक्यमुक्तं, कस्मिन् समये वाक्यमुक्तं तदपि अवगन्तव्यम्। तेनाधारेण निर्णयः कर्तव्यः। भवतु वेदवचनानि तु तादृशानि सन्ति येषां वाक्यानां सर्वेषु देशेषु सर्वेषु कालेषु समानतया एव अर्थः भवति,
किन्तु तथापि अत्र भगवत्पादाः कथयन्ति यद् एकमेव वाक्यं केनचित् उच्चारितं, केनचित् जनेन, केनचित् जीवेन, केनचित् मनुष्येण एकं वाक्यम् उच्चारितं, किन्तु तद्वाक्यं कस्मिन् देशे उक्तं, तद्वाक्यं कस्मिन् समये उक्तं, तेनाधारेण निर्णयः कर्तव्यः यदेतस्य वाक्यस्य तात्पर्यं किम्। तर्हि अत्रापि सोऽयं देवदत्तः इति तत्त्वमसि इति महावाक्यस्य उदाहरणाय प्रयुक्तमिदं वाक्यं वर्तते, सोऽयं देवदत्तः। एतस्मिन्नेव विषये पुनः अग्रे चर्चा भविष्यति, कालान्तरेण भविष्यति। इतः परं सोमवासरे इयं चर्चा भविष्यति इति निवेदयामि। तर्हि अत्र एतावदुक्त्वा पुनः द्वाभ्यां श्लोकाभ्याम् एतस्य व्याख्यानस्य अस्माभिः उपसंहारः क्रियते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।